श्री गणेशाय नमः नारद उवाच प्रणम्य सिरसा दिवरीत्र विनायक भक्तावासस्मरे नित्यमायुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रञ्च दशमं तु विनायकः एकादशं गणपतिं द्वादशै तु गजाननः द्वादशैः नामानि त्रिसन्ति पटे नर न च विघ्न भयंत सर्व सिद्धि प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनम पुत्रार्थी लभते पुत्रा मोक्षार्थी लभते गति जपे गणपति स्त्रोत्रसई फल लभे संवत्सरे च लभते नात्र संशय